जयादि होमम्। जयादि होमक कर्म समृद्ध्यर्थम् जयादि होमम् करिष्ये। चित्तञ्च स्वाहा चित्ताय इदं नमः। चित्तञ्च स्वाहा चित्ताय इदं नमः। आकोदञ्च स्वाहा आकोदाय इदं नमः। आकोदश्च स्वाहा आकोद्याय इदं नमः। विज्ञातञ्च स्वाहा विज्ञाताय इदं नमः। विज्ञानञ्च स्वाहा विज्ञानाय इदं नमः। मनश्च स्वाहा मनस इदं नमः। चक्वरीश्च स्वाहा चक्वरीभ्य इदं नमः। दर्शश्च स्वाहा दर्शाय इदं नमः। पूर्णमासश्च स्वाहा पूर्णमासाय इदं नमः। बृहच्च स्वाहा बृहद इदं नमः। रदन्तरश्च स्वाहा रदन्तराय इदं नमः। प्रजापतिर्जयानिन्द्राय विष्णे प्रायच्छदुग्रप्रदनाजे तदस्मै विश्वसमनमन्त सर्वास उग्रस्सहि हव्यो बभूव स्वाहा प्रजापतय इदं नमः। अग्निर्भूतानामधिपति समावत्पस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्ठस्य पुरोधायामस्मिन् धर्मन्नस्याम् देवहूत्यागम् स्वाहा अग्नय इदं नमः। इन्द्रो ज्येष्ठानामधिपति समावत्पस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्ठस्याम् पुरोधायामस्मिन् धर्मन्नस्याम् देवहूत्या स्वाहा इन्द्रायेदं नमः। यम प्रदेव्योरिवरे समावत्पस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्ठस्याम् पुरोधायामस्मिन् धर्मन्नस्याम् देवहूत्यागम् स्वाहा यमायेदं नमः। वायुरन्तरिक्षस्याधिपते समावत्पस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्ठस्याम् पुरोधायामस्मिन् धर्मन्नस्याम् देवहूत्यागम् स्वाहा वायव इदं नमः। सूर्यो देवो देवते समावत्पस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्ठस्याम् पुरोधायामस्मिन् धर्मन्नस्याम् देवहूत्यागम् स्वाहा सूर्याय इदं नमः। चन्द्रमा नक्षत्राणामधिपति समावत्पस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्ठस्याम् पुरोधायामस्मिन् धर्मन्नस्याम् देवहूत्यागम् स्वाहा चन्द्रमस इदं नमः। बृहस्पतिर्ब्रह्मणोऽधिपते समावत्पस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्ठस्याम् पुरोधायामस्मिन् धर्मन्नस्याम् देवहूत्यागम् स्वाहा बृहस्पतय इदं नमः। मित्रसत्यानामधिपति समावत्पस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्ठस्याम् पुरोधायामस्मिन् धर्मन्नस्याम् देवहूत्यागम् स्वाहा मित्राय इदं नमः। वरुणोपामधिपति समावत्पस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्ठस्याम् पुरोधायामस्मिन् धर्मन्नस्याम् देवहूत्यागम् स्वाहा वरुणाय इदं नमः। समुद्रस्रोत्यानामधिपति समावत्पस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्ठस्याम् पुरोधायामस्मिन् धर्मन्नस्याम् देवहूत्यागम् स्वाहा समुद्रायेदं नमः। तन्नकम् साम्राज्यानामधिपति तन्मावत्पस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्ठस्याम् पुरोधायामस्मिन् धर्मन्नस्याम् देवहूत्यागम् स्वाहा अन्नायेदं नमः। सोम ओषधीनामधिपति समावत्पस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्ठस्याम् पुरोधायामस्मिन् धर्मन्नस्याम् देवहूत्यागम् स्वाहा सोमायेदं नमः।
सविता प्रसवानामधिपतिस्तमावत्वस्मिन् ब्रह्मन्नस्मिन् चक्रे एस्यामातिष्ठस्याम् पुरोधायामस्मिन् धर्मन्नस्याम् देवहूत्यागुम् स्वाहा सवित्र इदं न मम रुद्रपशूनामधिपतिस्तमावत्वस्मिन् ब्रह्मन्नस्मिन् चक्रे एस्यामातिष्ठस्याम् पुरोधायामस्मिन् धर्मन्नस्याम् देवहूत्यागुम् स्वाहा रुद्राय अप उपस्पृश्या त्वष्टारूपाणामधिपतिः समावत्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रे एस्यामादिष्टस्यां पुरोधायामस्मिन् धर्मन्नस्यां देवहूत्यागुं स्वाहा त्वष्टैदं नमः विष्णुः पर्वतानामधिपतिः समावत्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रे एस्यामादिष्टस्यां पुरोधायामस्मिन् धर्मन्नस्यां देवहूत्यागुं स्वाहा विष्णव इदं नमः मरुतो गणानामधिपतयस्ते मा वन्द्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रे एस्यामादिष्टस्यां पुरोधायामस्मिन् धर्मन्नस्यां देवहूत्यागुं स्वाहा मरुद्भ्य इदं नमः पितरपितामहापरे वरे तथास्तथामहिहमावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे एस्यामादिष्टस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहूत्यागुं स्वाहा पितृभ्य इदं नमः अप उपस्पृश्य मन्त्रोक्तदेवताभ्य इदं नमः ृदाषाढ्रदधामाग्निर्गन्धर्वस्तस्यौषधयोत्तरसोर्जो नाम स इदं ब्रह्मक्षत्रं पातुता इदं ब्रह्मक्षत्रं वानुदस्मै स्वाहा अग्नये गन्धर्वाये दन्नमम ताभ्य स्वाहा ओषधीभ्यो सरोभ्य इदं नमम सगम्यो विश्वसामासोर्यो गन्धर्व स्तस्य मरीचयोत्तरस आयुवो नाम स इदं ब्रह्मक्षत्रं पातुता इदं ब्रह्मक्षत्रं वानुदस्मै स्वाहा सूर्याय गन्धर्वाये दन्नमम ताभ्य स्वाहा मरीचिभ्यो सरोभ्य इदं नमम सुयोम्न सूर्यरश्मिश्चन्द्रमा गन्धर्वस्तस्य नक्षत्राण्यप्सरसो बेकुरयो नाम स इदं ब्रह्मक्षत्रं पातुता इदं ब्रह्मक्षत्रं पान्दुतस्मै स्वाहा चन्द्रमसे गन्धर्वाये दन्नमम ताभ्य स्वाहा नक्षत्रेभ्यो सरोभ्य इदं नमम बुद्ध्युस्वपर्णो यज्ञो गन्धर्वस्तस्य दक्षिणा अप्सरसस्तवा नाम स इदं ब्रह्मक्षत्रं पातुता इदं ब्रह्मक्षत्रं वान्दुतस्मै स्वाहा यज्ञाय गन्धर्वाये दन्नमम ताभ्य स्वाहा दक्षिणाभ्योऽप्सरोभ्य इदं नमम प्रजापतिर्विश्वकर्मा मनो गन्धर्वस्तस्य ऋक्सामान्यप्सरसो वह्नयो नाम स इदं ब्रह्मक्षत्रं पातुता इदं ब्रह्मक्षत्रं वान्दुतस्मै स्वाहा मनसे गन्धर्वाये दन्नमम ताभ्य स्वाहा ऋक्सामेभ्योऽप्सरोभ्य इदं नमम यजिरो विश्वव्यथावातो गन्धर्वस्तस्यापोत्तरसो मुदामस इदं ब्रह्मक्षत्रं वादुदा इदं ब्रह्मक्षत्रं वान्दुतस्मै स्वाहा वाताय गन्धर्वाये दन्नमम ताभ्य स्वाहा अभ्योप्सरोभ्य इदं नमम भुवनस्य वधेयस्य त उपरि गृहा इह च स नो रास्वाद्यानिगं रायस्पोषकं सुवेद्यगं दम्बत्सरीणगं स्वस्तिग्रस्वाहा भुवनस्य पत्ये इदं नमम
sarvam vaivo orna budhih sarvam eva apnode ato iyam vaivo orna budhih asyam eva pratidishtate saptade agne samida saptajipva saptarshaya saptadama priyani sapta hotra sapta dhatva yajanti sapta yonira pranasva prena swaha agnaye sapta vada idanna mama om tat sat.